Hindustani vocal will be performing 4 bhajans. First the Ganesh bhajan, then the Devi bhajan, and the last 2 Krishna bhajans. विनायकं भज गजाननं एकदन्तं उमासुतं विनायकं भज गजाननं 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 विनायकं भज गजाननं विनायकं भज गजाननं विघ्नहारकं शिवनन्दनं विघ्नहारकं शिवनन्दनं विघ्नदायकं गजाननं विघ्नहारकं शिवनन्दनं विद्यादायकं गजाननं गजाननं भज गजाननं गजाननं भज गजाननं विनायकं भज गजाननं विनायकं भज गजाननं एकदन्तं उमासुतं विनायकं भज गजाननं लम्बोदरं भवरोगभैषजं विनायकं भज गजाननं गजाननं भज गजाननं विनायकं भज गजाननं विनायकं भज गजाननं एकदन्तं उमासुतं विनायकं भज गजाननं चिदानन्दरूपं गणेशं चिदानन्दरूपं गणेशं चिदाभाषकं गजाननं चिदानन्दरूपं गणेशं चिदाभाषकं गजाननं प्रणवाकारं सकलसुखदं हरितविदूरम् उमासुतं विनायकं भज गजाननं विनायकं